ॐ श्री गुरुभ्यो नमः हरिः ॐ विष्णुः विशालारुणपद्मनेत्रम् विभान्तमीशाम्बुजयोनिपूजितम् सनातनं सन्मतिशोदितं परम् उमां समाध्यं सततं प्रपद्ये कल्याणदं कामफलप्रदायकम् कारुण्यरूपं कलिकल्मषग्नं कलानिधिं कामतनुजमाद्यं नमामि लक्ष्मीशं अहं महान्तम् पीताम्बरं भृङ्गनिभं पितामहप्रमुख्यवन्द्यं जगदादिदेवम् किरीटकेयूरमुखैः प्रशोभितम् श्रीकेशवम् संततमानतोऽस्मि भुजङ्गकल्पं भुवनैकनाथं पुनः पुनः स्वीकृतकायमाध्यं पुरन्दराध्यैरपि वन्दितं सदा मुकुन्दमत्यन्त मनोहरं भजे क्षीराम्बुरशेरभितस्फुरन्तं सयानमाद्यन्त विहीनमव्ययम् सत्सेवितम् सारसनाभमुच्चैर्विघोषितम् केशिनिषूदनं भजे भक्तार्तिहन्तारमगर्निशं तं मुनीन्द्रपुष्पाञ्जलिपादपङ्कजम् भवाग्नमादारमहाश्रयं परं परापरं पङ्कजलोचनं भजे नारायणं दानवकाननानलं नतप्रियं नामविहीन मव्ययं हर्तुं भुवो भारमनन्त विग्रहं स्वस्वीकृत क्षमावरमीडितोऽस्मि नमोऽस्तु ते नाथ वरप्रदायिन् नमोऽस्तु ते केशव किं करोऽस्मि नमोऽस्तु ते नारद पूजिताङ्ग्रे नमो नमस्त्वश्चरणं प्रपद्ये विष्णुवष्टकमिधं पुण्यम् यः पठेद्भक्तितो नरः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति
इति श्रीनारायण गुरुविरचितम् श्रीविष्णुवष्टकम् सम्पूर्णम्।